पृथिव्याः दक्षिणदिग्भागमूले अंटार्क्टिका प्रदेशे कश्चित् पर्वतः वास्तविकप्रकारेण प्रतिदिनं 6 लक्षरूप्यमूल्यकं धातुरूपेण विद्यमानं सुवर्णमुद्गमति इति वैज्ञानिकाः सामीप्ये समजानन्ति। इदं हि श्रुत्वा सर्वेपि जनाः कथमयम् आग्नेयाद्रिः एतादृशम् अद्भुतं सन्तनोति, कथं वा वयं तदुपयुज्य धनिकाः भवेम इति चिन्तयन्तः सर्वेपि जनाः चित्तविक्षेपलक्ष्यभूताः अभूवन्। एतत् पर्वतस्थः प्रदेशः वास्तुतस्तु बहु श्रमोपसर्पणीयः देशः अंटार्क्टिका मध्ये वर्तते। किन्तु वयं केवलं स्वप्नेष्वेव अस्मद् वपुषः गोचरीभूतः वर्तते। किमिदमुपयुज्य सर्वेपि जनाः धनिकाः भविष्यन्ति उत केवलं प्रकृतिसौन्दर्यस्तवमात्रम् इदं भविष्यति। कमेण्ट् सेक्षन् मध्ये विभजत पुनर्मिलामः।